ॐ एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरं मृतसञ्जीवनं नाम्ना कवचं प्रजपेत् सदा। सारात् सारतरं पुण्यं गुह्याद् गुह्यतरं शुभं महादेवस्य कवचं मृतसञ्जीवनामकं। समाहितमना भूत्वा शृणुष्व कवचं शुभं। श्रुत्वेतद्दिव्यकवचं रहस्यं कुरु सर्वदा। वराभयकरो यजवा सर्वदेवनिषेवितः मृत्युञ्जयो महादेव प्राचा मां पातु सर्वदा। दधानशक्तिमभयां त्रिमुखं षड्भुजा प्रभुः सदाशिवोऽग्निरूपी मां आग्नेयां पातु सर्वदा। अष्टाध्वजभुजोपेतो दण्डाभयकरो विभुः यमरूपी महादेवो दक्षिणास्यां सदावतु। खड्गाभयकरो धीरो रक्षो गणनिषेवितः रक्षोरूपी महेशो मां नैऋत्यां सर्वदावतु। पाशाभयभुजः सर्व रत्नाकरनिषेवितः वरुणात्मा महादेव पश्चिमे मां सदावतु। गदाभयकरप्राण नायकः सर्वदा गतिः वायव्यां वारुरात्मा मां शङ्करः पातु सर्वदा। शङ्खाभयकरो स्तोमां नायकः परमेश्वरः सर्वात्मा नन्ददिग्भागे पातु मां शङ्करप्रभुः। शूलाभयकरः सर्व विद्यानामधिनायकः ईशानात्मा तथेशान्यां पातु मां परमेश्वरः। ऊर्ध्वभागे ब्रह्मरूपी विश्वात्माधः सदावतु। शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः। भूमध्यं सर्वलोकेश स्त्रीणेते लोचनेवतु। भ्रूयुग्मं गिरिशः पातु कर्णो पातु महेश्वरः। नासिकायां मे महादेव अष्टो पातु वृषध्वजः। जिह्वा मे दक्षिणामूर्ति दन्तान् मे गिरिशोऽवतु। मृत्युञ्जयमुखं पातु कण्ठं मे नागभूषणः। पिनाकी मत्करो पातु त्रिशूली हृदयं मम। पञ्चवक्त्रस्तनो पातु उदरं जगदीश्वरः। नाभिं पातु विरूपाक्ष पार्श्वो मे पार्वतीपतिः। कटिद्वयं गिरीशो मे पृष्ठं मे प्रमथाधिपः। गुह्यं महेश्वरः पातु मुमोरो पातु भैरवः। जानुने मे जगद्धरता जङ्घे मे जगदम्बिका। पादौ मे सततं पातु लोकवन्द्यं सदाशिवः। गिरिशः पातु मे भार्या भव पातु सुतान् मम। मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः। सर्वाङ्गं मे सदा पातु कालकाल सदाशिवः। एतत्ते कवचं पुण्यं देवता न च दुर्लभं। मृतसञ्जीवनं नाम्ना महादेवेन कीर्तितं। सहस्रावर्तनं चास्य पुरश्चरणमितीरितं। यः पठेत् शृणुया नित्यं श्रावयेत्सु समाहितः। अकालमृत्युनिर्जत्य सदायुष्यं समश्रुते। हस्तेनैवा यदा स्पृष्टा मृतं सञ्जीवतात्यसो। अधयो व्याधयस्तस्य न भवन्ति कदाचन। कालमृत्युमपि प्राप्तो मसो जयति सर्वदा। अणिमादिगुणेश्वर्यं लभते मानवोत्तमः। युद्धारम्भे पठेद्वेद 28वारकं। युद्धमध्ये स्थितः शत्रु सद्य सर्वे न दृश्यते। न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै। विजयं लभते देव युद्धमध्येऽपि सर्वदा। प्रातरुत्थाय सततं यः पठेत् कवचं शुभम्। अक्षय्य लभते सौख्यमिह लोके परत्र च। सर्वव्याधिर्विनिर्मुक्त सर्वरोगविवर्जितः। अजरामरुणो भूत्वा सदा षोडशवार्षिकः। विरिञ्चखिलान् लोकान् प्राप्यं भोगांश्च दुर्लभा। तस्मादिदं महागोप्यं कवचं समदाहृतम्। मृतसञ्जीवनं नाम्ना देवतेरपि दुर्लभम्। इति श्रीवसिष्ठकृतं मृतसञ्जीवनं स्तोत्रं सम्पूर्णम्। ॐ एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरं। मृतसञ्जीवनं नाम्ना कवचं प्रजपे सदा। सारात् सारतरं पुण्यं गुह्याद् गुह्यतरं शुभं। महादेवस्य कवचं मृतसञ्जीवनामकं। समाहितमना भूत्वा शृणुष्व कवचं शुभं। श्रुत्वेतद्दिव्यकवचं रहस्यं कुरु सर्वदा। वराभयकरो यजवा सर्वदेवनिषेवितः। मृत्युञ्जयो महादेव प्राचा मां पातु सर्वदा। दधानशक्तिमभयां त्रिमुखं षड्भुजा प्रभुः। सदाशिवोऽग्निरूपी मा आग्नेयां पातु सर्वदा। अष्टाध्वजभुजोपेतो दण्डाभयकरो विभुः। यमरूपी महादेवो दक्षिणास्यां सदावतु। खड्गाभयकरो धीरो रक्षो गणनिषेवितः। रक्षोरूपी महेशो मां नैऋत्यां सर्वदावतु। पाशाभयभुजः सर्व रत्नाकरनिषेवितः। वरुणात्मा महादेव पश्चिमे मां सदावतु। गदाभयकरप्राण नायकः सर्वदा गतिः। वायव्यां वारुरात्मा मां शङ्करः पातु सर्वदा। शङ्खाभयकरोऽस्तु मां नायकः परमेश्वरः। सर्वात्मा नन्ददिग्भागे पातु मां शङ्करप्रभुः। शूलाभयकरः सर्व विद्यानामधिनायकः। ईशानात्मा तथेशान्यां पातु मां परमेश्वरः। ऊर्ध्वभागे ब्रह्मरूपी विश्वात्माधः सदावतु। शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः। भूमध्यं सर्वलोकेश स्त्रीणेते लोचनेवतु। भ्रूयुग्मं गिरिशः पातु कर्णो पातु महेश्वरः। नासिकायां मे महादेव अष्टो पातु वृषध्वजः। जिह्वा मे दक्षिणामूर्ति दन्तान् मे गिरिशोऽवतु। मृत्युञ्जयमुखं पातु कण्ठं मे नागभूषणः। पिनाकी मत्करो पातु त्रिशूली हृदयं मम। पञ्चवक्त्रस्तनो पातु। भूधरं जगदीश्वरः। नाभिं पातु विरूपाक्ष पार्श्वो मे पार्वतीपतिः। कटिद्वयं गिरीशो मे पृष्ठं मे प्रमथाधिपः। गुह्यं महेश्वरः पातु मुमोरो पातु भैरवः। जानुने मे जगद्धर्ता जङ्घे मे जगदम्बिका। पादौ मे सततं पातु लोकवन्द्यं सदाशिवः। गिरिशः पातु मे भार्या भव पातु सुतान् मम। मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः। सर्वाङ्गं मे सदा पातु कालकाल सदाशिवः। एतत्ते कवचं पुण्यं देवता न च दुर्लभम्। मृतसञ्जीवनं नाम्ना महादेवेन कीर्तितं। सहस्रावर्तनं चास्य पुरश्चरणमितीरितं। यः पठेत् शृणुयात् नित्यं श्रावयेत्सु समाहितः। अकालमृत्युनिर्जत्य सदायुष्यं समश्रुते। हस्तेनैव यदा स्पृष्टा मृतं सञ्जीवतात्यसो। अधयो व्याधयस्तस्य न भवन्ति कदाचन। कालमृत्युमपि प्राप्तमसो जयति सर्वदा। अणिमादिगुणेश्वर्यं लभते मानवोत्तमः। युद्धारम्भे पठेद्वेद 28वारकम्। युद्धमध्ये स्थितः शत्रु सद्य सर्वे न दृश्यते। न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै। विजयं लभते देव युद्धमध्येऽपि सर्वदा। प्रातरुत्थाय सततं यः पठेत् कवचं शुभम्। अक्षय्य लभते सौख्यमिह लोके परत्र च। सर्वव्याधिर्विनिर्मुक्त सर्वरोगविवर्जितः। अजरामरुणो भूत्वा सदा षोडशवार्षिकः। विरिञ्चखिलान् लोकान् प्राप्यं भोगांश्च दुर्लभान्। तस्मादिदं महागोप्यं कवचं समदाहृतम्। मृतसञ्जीवनं नाम्ना देवतेरपि दुर्लभम्। इति श्रीवसिष्ठकृतं मृतसञ्जीवनं स्तोत्रं सम्पूर्णम्। ॐ एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरं। मृतसञ्जीवनं नाम्ना कवचं प्रजपे सदा। सारात् सारतरं पुण्यं गुह्याद् गुह्यतरं शुभं। महादेवस्य कवचं मृतसञ्जीवनामकं। समाहितमना भूत्वा शृणुष्व कवचं शुभं। श्रुत्वेतद्दिव्यकवचं रहस्यं कुरु सर्वदा। वराभयकरो यजवा सर्वदेवनिषेवितः। मृत्युञ्जयो महादेव प्राचा मां पातु सर्वदा। दधानशक्तिमभयां त्रिमुखं षड्भुजा प्रभुः। सदाशिवोऽग्निरूपी मा आग्नेयां पातु सर्वदा। अष्टाध्वजभुजोपेतो दण्डाभयकरो विभुः। यमरूपी महादेवो दक्षिणास्यां सदावतु। खड्गाभयकरो धीरो रक्षो गणनिषेवितः। रक्षोरूपी महेशो मां नैऋत्यां सर्वदावतु। पाशाभयभुजः सर्व रत्नाकरनिषेवितः। वरुणात्मा महादेव पश्चिमे मां सदावतु। गदाभयकरप्राण नायकः सर्वदा गतिः। वायव्यां वारुरात्मा मां शङ्करः पातु सर्वदा। शङ्खाभयकरोऽस्तु मां नायकः परमेश्वरः। सर्वात्मा नन्ददिग्भागे पातु मां शङ्करप्रभुः। शूलाभयकरः सर्वविद्यानामधिनायकः। ईशानात्मा तथेशान्यां पातु मां परमेश्वरः। ऊर्ध्वभागे ब्रह्मरूपी विश्वात्माधः सदावतु। शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः। भूमध्यं सर्वलोकेश स्त्रीणेते लोचनेवतु। भ्रूयुग्मं गिरिशः पातु कर्णो पातु महेश्वरः। नासिकायां मे महादेव अष्टो पातु वृषध्वजः। जिह्वा मे दक्षिणामूर्ति दन्तान् मे गिरिशोऽवतु। मृत्युञ्जयमुखं पातु कण्ठं मे नागभूषणः। पिनाकी मत्करो पातु त्रिशूली हृदयं मम। पञ्चवक्त्रस्तनो पातु उदरं जगदीश्वरः। नाभिं पातु विरूपाक्ष पार्श्वो मे पार्वतीपतिः। कटिद्वयं गिरीशो मे पृष्ठं मे प्रमथाधिपः। गुह्यं महेश्वरः पातु मुमोरो पातु भैरवः। जानुने मे जगद्धरता जङ्घे मे जगदम्बिका। पादौ मे सततं पातु लोकवन्द्यं सदाशिवः। गिरिशः पातु मे भार्या भव पातु सुतान् मम। मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः। सर्वाङ्गं मे सदा पातु कालकाल सदाशिवः। एतत्ते कवचं पुण्यं देवता न च दुर्लभम्। मृतसञ्जीवनं नाम्ना महादेवेन कीर्तितं। सहस्रावर्तनं चास्य पुरश्चरणमितीरितं। यः पठेत् शृणुया नित्यं श्रावयेत्सु समाहितः। अकालमृत्युनिर्जत्य सदायुष्यं समश्रुते। हस्तेनैवा यदा स्पृष्टा मृतं सञ्जीवतात्यसो। अधयो व्याधयस्तस्य न भवन्ति कदाचन। कालमृत्युमपि प्राप्तमसो जयति सर्वदा। अणिमादिगुणेश्वर्यं लभते मानवोत्तमः। युद्धारम्भे पठेद्वेद अष्टाविंशतिवारकं। युद्धमध्ये स्थितः शत्रु सद्य सर्वे न दृश्यते। न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै। विजयं लभते देव युद्धमध्येऽपि सर्वदा। प्रातरुत्थाय सततं यः पठेत् कवचं शुभम्। अक्षय्य लभते सौख्यमिह लोके परत्र च। सर्वव्याधिर्विनिर्मुक्त सर्वरोगविवर्जितः। अजरामरुणो भूत्वा सदा षोडशवार्षिकः। विरिञ्चखिलान् लोकान् प्राप्यं भोगांश्च दुर्लभान्। तस्मादिदं महागोप्यं कवचं समदाहृतम्। मृतसञ्जीवनं नाम्ना देवतेरपि दुर्लभम्। इति श्रीवसिष्ठकृतं मृतसञ्जीवनं स्तोत्रं सम्पूर्णम्। ॐ एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरं। मृतसञ्जीवनं नाम्ना कवचं प्रजपेत् सदा। सारात् सारतरं पुण्यं गुह्याद् गुह्यतरं शुभं। महादेवस्य कवचं मृतसञ्जीवनामकम्। समाहितमना भूत्वा शृणुष्व कवचं शुभम्। श्रुत्वेतद्दिव्यकवचं रहस्यं कुरु सर्वदा। वराभयकरो यजवा सर्वदेवनिषेवितः। मृत्युञ्जयो महादेव प्राचा मां पातु सर्वदा। दधानशक्तिमभयां त्रिमुखं षड्भुजा प्रभुः। सदाशिवोऽग्निरूपी मां आग्नेयां पातु सर्वदा। अष्टाध्वजभुजोपेतो दण्डाभयकरो विभुः। यमरूपी महादेवो दक्षिणास्यां सदावतु। खड्गाभयकरो धीरो रक्षो गणनिषेवितः। रक्षोरूपी महेशो मां नैऋत्यां सर्वदावतु। पाशाभयभुजः सर्व रत्नाकरनिषेवितः। वरुणात्मा महादेव पश्चिमे मां सदावतु। गदाभयकरप्राण नायकः सर्वदा गतिः। वायव्यां वारुरात्मा मां शङ्करः पातु सर्वदा। शङ्खाभयकरोऽस्तु मां नायकः परमेश्वरः। सर्वात्मा नन्ददिग्भागे पातु मां शङ्करप्रभुः। शूलाभयकरः सर्व विद्यानामधिनायकः। ईशानात्मा तथेशान्यां पातु मां परमेश्वरः। ऊर्ध्वभागे ब्रह्मरूपी विश्वात्माधः सदावतु। शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः। भूमध्यं सर्वलोकेश स्त्रीणेते लोचनेवतु। भ्रूयुग्मं गिरिशः पातु कर्णो पातु महेश्वरः। नासिकायां मे महादेव अष्टो पातु वृषध्वजः। जिह्वा मे दक्षिणामूर्ति दन्तान् मे गिरिशोऽवतु। मृत्युञ्जयमुखं पातु कण्ठं मे नागभूषणः। पिनाकी मत्करो पातु त्रिशूली हृदयं मम। पञ्चवक्त्रस्तनो पातु उदरं जगदीश्वरः। नाभिं पातु विरूपाक्ष पार्श्वो मे पार्वतीपतिः। कटिद्वयं गिरीशो मे पृष्ठं मे प्रमथाधिपः। गुह्यं महेश्वरः पातु मुमोरो पातु भैरवः। जानुने मे जगद्धर्ता जङ्घे मे जगदम्बिका। पादौ मे सततं पातु लोकवन्द्यं सदाशिवः। गिरिशः पातु मे भार्या भव पातु सुतान् मम। मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः। सर्वाङ्गं मे सदा पातु कालकाल सदाशिवः। एतत्ते कवचं पुण्यं देवता न च दुर्लभम्। मृतसञ्जीवनं नाम्ना महादेवेन कीर्तितं। सहस्रावर्तनं चास्य पुरश्चरणमितीरितं। यः पठेत् शृणुया नित्यं श्रावयेत्सु समाहितः। अकालमृत्युनिर्जत्य सदायुष्यं समश्रुते। हस्तेनैवा यदा स्पृष्टा मृतं सञ्जीवतात्यसो। अधयो व्याधयस्तस्य न भवन्ति कदाचन। कालमृत्युमपि प्राप्तमसो जयति सर्वदा। अणिमादिगुणेश्वर्यं लभते मानवोत्तमः। युद्धारम्भे पठेद्वेद अष्टाविंशतिवारकं। युद्धमध्ये स्थितः शत्रु सद्य सर्वे न दृश्यते। न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै। विजयं लभते देव युद्धमध्येऽपि सर्वदा। प्रातरुत्थाय सततं यः पठेत् कवचं शुभम्। अक्षय्य लभते सौख्यमिह लोके परत्र च। सर्वव्याधिर्विनिर्मुक्त सर्वरोगविवर्जितः। अजरामरुणो भूत्वा सदा षोडशवार्षिकः। विरिञ्चखिलान् लोकान् प्राप्यं भोगांश्च दुर्लभान्। तस्मादिदं महागोप्यं कवचं समदाहृतम्। मृतसञ्जीवनं नाम्ना देवतेरपि दुर्लभम्। इति श्रीवसिष्ठकृतं मृतसञ्जीवनं स्तोत्रं सम्पूर्णम्। ॐ एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरं। मृतसञ्जीवनं नाम्ना कवचं प्रजपे सदा। सारात् सारतरं पुण्यं गुह्याद् गुह्यतरं शुभं। महादेवस्य कवचं मृतसञ्जीवनामकं। समाहितमना भूत्वा शृणुष्व कवचं शुभं। श्रुत्वेतद्दिव्यकवचं रहस्यं कुरु सर्वदा। वराभयकरो यजवा सर्वदेवनिषेवितः। मृत्युञ्जयो महादेव प्राचा मां पातु सर्वदा। दधानशक्तिमभयां त्रिमुखं षड्भुजा प्रभुः। सदाशिवोऽग्निरूपी मा आग्नेयां पातु सर्वदा। अष्टाध्वजभुजोपेतो दण्डाभयकरो विभुः। यमरूपी महादेवो दक्षिणास्यां सदावतु। खड्गाभयकरो धीरो रक्षो गणनिषेवितः। रक्षोरूपी महेशो मां नैऋत्यां सर्वदावतु। पाशाभयभुजः सर्व रत्नाकरनिषेवितः। वरुणात्मा महादेव पश्चिमे मां सदावतु। गदाभयकरप्राण नायकः सर्वदा गतिः। वायव्यां वारुरात्मा मां शङ्करः पातु सर्वदा। शङ्खाभयकरोऽस्तु मां नायकः परमेश्वरः। सर्वात्मा नन्ददिग्भागे पातु मां शङ्करप्रभुः। शूलाभयकरः सर्व विद्यानामधिनायकः। ईशानात्मा तथेशान्यां पातु मां परमेश्वरः। ऊर्ध्वभागे ब्रह्मरूपी विश्वात्माधः सदावतु। शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः। भूमध्यं सर्वलोकेश स्त्रीणेते लोचनेवतु। भ्रूयुग्मं गिरिशः पातु कर्णो पातु महेश्वरः। नासिकायां मे महादेव अष्टो पातु वृषध्वजः। जिह्वा मे दक्षिणामूर्ति दन्तान् मे गिरिशोऽवतु। मृत्युञ्जयमुखं पातु कण्ठं मे नागभूषणः। पिनाकी मत्करो पातु त्रिशूली हृदयं मम। पञ्चवक्त्रस्तनो पातु उदरं जगदीश्वरः। नाभिं पातु विरूपाक्ष पार्श्वो मे पार्वतीपतिः। कटिद्वयं गिरीशो मे पृष्ठं मे प्रमथाधिपः। गुह्यं महेश्वरः पातु मुमोरो पातु भैरवः। जानुने मे जगद्धरता जङ्घे मे जगदम्बिका। पादौ मे सततं पातु लोकवन्द्यं सदाशिवः। गिरिशः पातु मे भार्या भव पातु सुतान् मम। मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः। सर्वाङ्गं मे सदा पातु कालकाल सदा शिवः। एतत्ते कवचं पुण्यं देवता न च दुर्लभं। मृतसञ्जीवनं नाम्ना महादेवेन कीर्तितं। सहस्रावर्तनं चास्य पुरश्चरणमितीरितं। यः पठेत् शृणुयात् नित्यं श्रावयेत् सुसमाहितः। अकालमृत्युनिर्जत्य सदायुष्यं समश्रुते। हस्तेनैवा यदा स्पृष्टा मृतं सञ्जीवतात्यसो। अधयो व्याधयस्तस्य न भवन्ति कदाचन। कालमृत्युमपि प्राप्तो मसो जयति सर्वदा। अणिमादिगुणेश्वर्यं लभते मानवोत्तमः। युद्धारम्भे पठेद्वेद अष्टाविंशतिवारकं। युद्धमध्ये स्थितः शत्रु सद्य सर्वे न दृश्यते। न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै। विजयं लभते देव युद्धमध्येऽपि सर्वदा। प्रातरुत्थाय सततं यः पठेत् कवचं शुभम्। अक्षय्य लभते सौख्यमिह लोके परत्र च। सर्वव्याधिर्विनिर्मुक्त सर्वरोगविवर्जितः। अजरामरुणो भूत्वा सदा षोडशवार्षिकः। विरिञ्चखिलान् लोकान् प्राप्यं भोगांश्च दुर्लभान्। तस्मादिदं महागोप्यं कवचं समदाहृतम्। मृतसञ्जीवनं नाम्ना देवतेरपि दुर्लभम्। इति श्रीवसिष्ठकृतं मृतसञ्जीवनं स्तोत्रं सम्पूर्णम्। ॐ एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरं। मृतसञ्जीवनं नाम्ना कवचं प्रजपे सदा। सारात् सारतरं पुण्यं गुह्याद् गुह्यतरं शुभं। महादेवस्य कवचं मृतसञ्जीवनामकं। समाहितमना भूत्वा शृणुष्व कवचं शुभं। श्रुत्वेतद्दिव्यकवचं रहस्यं कुरु सर्वदा। वराभयकरो यजवा सर्वदेवनिषेवितः। मृत्युञ्जयो महादेव प्राचा मां पातु सर्वदा। दधानशक्तिमभयां त्रिमुखं षड्भुजा प्रभुः। सदाशिवोऽग्निरूपी मा आग्नेयां पातु सर्वदा। अष्टाध्वजभुजोपेतो दण्डाभयकरो विभुः। यमरूपी महादेवो दक्षिणास्यां सदावतु। खड्गाभयकरो धीरो रक्षो गणनिषेवितः। रक्षोरूपी महेशो मां नैऋत्यां सर्वदावतु। पाशाभयभुजः सर्व रत्नाकरनिषेवितः। वरुणात्मा महादेव पश्चिमे मां सदावतु। गदाभयकरप्राण नायकः सर्वदा गतिः। वायव्यां वारुरात्मा मां शङ्करः पातु सर्वदा। शङ्खाभयकरोऽस्तु मां नायकः परमेश्वरः। सर्वात्मा नन्ददिग्भागे पातु मां शङ्करप्रभुः। शूलाभयकरः सर्व विद्यानामधिनायकः। ईशानात्मा तथेशान्यां पातु मां परमेश्वरः। ऊर्ध्वभागे ब्रह्मरूपी। विश्ववात्माधः सदावतु। शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः। भूमध्यं सर्वलोकेश स्त्रीणेते लोचनेवतु। भ्रूयुग्मं गिरिशः पातु कर्णो पातु महेश्वरः। नासिकायां मे महादेव अष्टो पातु वृषध्वजः। जिह्वा मे दक्षिणामूर्ति दन्तान् मे गिरिशोऽवतु। मृत्युञ्जयमुखं पातु कण्ठं मे नागभूषणः। पिनाकी मत्करो पातु त्रिशूली हृदयं मम। पञ्चवक्त्रस्तनो पातु उदरं जगदीश्वरः। नाभिं पातु विरूपाक्ष पार्श्वो मे पार्वतीपतिः। कटिद्वयं गिरीशो मे पृष्ठं मे प्रमथाधिपः। गुह्यं महेश्वरः पातु मुमोरो पातु भैरवः। जानुने मे जगद्धरता जङ्घे मे जगदम्बिका। पादौ मे सततं पातु लोकवन्द्यं सदाशिवः। गिरिशः पातु मे भार्या भव पातु सुतान् मम। मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः। सर्वाङ्गं मे सदा पातु कालकाल सदाशिवः। एतत्ते कवचं पुण्यं देवता न च दुर्लभम्। मृतसञ्जीवनं नाम्ना महादेवेन कीर्तितं। सहस्रावर्तनं चास्य पुरश्चरणमितीरितं। यः पठेत् शृणुया नित्यं श्रावयेत्सु समाहितः। अकालमृत्युनिर्जत्य सदायुष्यं समश्रुते। हस्तेनैवा यदा स्पृष्टा मृतं सञ्जीवतात्यसो। अधयो व्याधयस्तस्य न भवन्ति कदाचन। कालमृत्युमपि प्राप्तो जयति सर्वदा। अणिमादिगुणेश्वर्यं लभते मानवोत्तमः। युद्धारम्भे पठेद्वेद अष्टाविंशतिवारकम्। युद्धमध्ये स्थितः शत्रु सद्य सर्वे न दृश्यते। न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै। विजयं लभते देव युद्धमध्येऽपि सर्वदा। प्रातरुत्थाय सततं यः पठेत् कवचं शुभम्। अक्षय्य लभते सौख्यमिह लोके परत्र च। सर्वव्याधिर्विनिर्मुक्त सर्वरोगविवर्जितः। अजरामरुणो भूत्वा सदा षोडशवार्षिकः। विरिञ्चखिलान् लोकान् प्राप्यं भोगांश्च दुर्लभा। तस्मादिदं महागोप्यं कवचं समदाहृतम्। मृतसञ्जीवनं नाम्ना देवतेरपि दुर्लभम्। इति श्रीवसिष्ठकृतं मृतसञ्जीवनं स्तोत्रं सम्पूर्णम्। ॐ एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरं। मृतसञ्जीवनं नाम्ना कवचं प्रजपे सदा। सारात्सारतरं पुण्यं गुह्याद्गुह्यतरं शुभं। महादेवस्य कवचं मृतसञ्जीवनामकं। समाहितमना भूत्वा शृणुष्व कवचं शुभं। श्रुत्वेतद्दिव्यकवचं रहस्यं कुरु सर्वदा। वराभयकरो यजवा सर्वदेवनिषेवितः। मृत्युञ्जयो महादेव प्राचा मां पातु सर्वदा। दधानशक्तिमभयां त्रिमुखं षड्भुजा प्रभुः। सदाशिवोऽग्निरूपी मा आग्नेयां पातु सर्वदा। अष्टादशभुजोपेतो दण्डाभयकरो विभुः यमरूपी महादेवो दक्षिणास्यां सदावतु। खड्गाभयकरो धीरो रक्षो गणनिषेवितः रक्षोरूपी महेशो मा नैऋत्यां सर्वदावतु। पाशाभयभुजः सर्व रत्नाकरनिषेवितः वरुणात्मा महादेव पश्चिमे मां सदावतु। गदाभयकरप्राण नायकः सर्वदा गतिः वायव्यां वारुरात्मा मां शङ्करः पातु सर्वदा। शङ्खाभयकरोऽस्तु मां नायकः परमेश्वरः सर्वात्मा नन्ददिग्भागे पातु मां शङ्करप्रभुः। शूलाभयकरः सर्व विद्यानामधिनायकः ईशानात्मा तथेशान्यां पातु मां परमेश्वरः। ऊर्ध्वभागे ब्रह्मरूपी विश्वात्माधः सदावतु शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः। भूमध्यं सर्वलोकेश स्त्रीणेते लोचनेवतु भ्रूयुग्मं गिरिशः पातु कर्णो पातु महेश्वरः। नासिकायां मे महादेव अष्टो पातु वृषध्वजः जिह्वा मे दक्षिणामूर्ति दन्तान् मे गिरिशोऽवतु। मृत्युञ्जयमुखं पातु कण्ठं मे नागभूषणः पिनाकी मत्करो पातु त्रिशूली हृदयं मम। पञ्चवक्त्रस्तनो पातु उदरं जगदीश्वरः नाभिं पातु विरूपाक्ष पार्श्वो मे पार्वतीपतिः। कटिद्वयं गिरीशो मे पृष्ठं मे प्रमथाधिपः गुह्यं महेश्वरः पातु मुमोरो पातु भैरवः। जानुने मे जगद्धरता जङ्घे मे जगदम्बिका पादौ मे सततं पातु लोकवन्द्यं सदाशिवः। गिरिशः पातु मे भार्या भव पातु सुतान् मम। मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः सर्वाङ्गं मे सदा पातु कालकाल सदाशिवः। एतत्ते कवचं पुण्यं देवता न च दुर्लभं मृतसञ्जीवनं नाम्ना महादेवेन कीर्तितं। सहस्रावर्तनं चास्य पुरश्चरणमितीरितं यः पठेत् शृणुया नित्यं श्रावयेत्सु समाहितः। अकालमृत्युनिर्जत्य सदायुष्यं समश्रुते हस्तेनैवा यदा स्पृष्टा मृतं सञ्जीवतात्यसो। अधयो व्याधयस्तस्य न भवन्ति कदाचन कालमृत्युमपि प्राप्तो जयति सर्वदा। अणिमादिगुणेश्वर्यं लभते मानवोत्तमः। युद्धारम्भे पठेद्वेद अष्टाविंशतिवारकं युद्धमध्ये स्थितः शत्रु सद्य सर्वे न दृश्यते। न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै। विजयं लभते देव युद्धमध्येऽपि सर्वदा। प्रातरुत्थाय सततं यः पठेत् कवचं शुभम् अक्षय्य लभते सौख्यमिह लोके परत्र च। सर्वव्याधिर्विनिर्मुक्त सर्वरोगविवर्जितः अजरामरुणो भूत्वा सदा षोडशवार्षिकः। विरिञ्चखिलान् लोकान् प्राप्यं भोगांश्च दुर्लभा। तस्मादिदं महागोप्यं कवचं समदाहृतम्। मृतसञ्जीवनं नाम्ना देवतेरपि दुर्लभम्। इति श्रीवसिष्ठकृतं मृतसञ्जीवनं स्तोत्रं सम्पूर्णम्। ॐ एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरं मृतसञ्जीवनं नाम्ना कवचं प्रजपेत् सदा। सारात्सारतरं पुण्यं गुह्याद्गुह्यतरं शुभं महादेवस्य कवचं मृतसञ्जीवनामकं। समाहितमना भूत्वा शृणुष्व कवचं शुभं। श्रुत्वेतद्दिव्यकवचं रहस्यं कुरु सर्वदा। वराभयकरो यजवा सर्वदेवनिषेवितः मृत्युञ्जयो महादेव प्राचा मां पातु सर्वदा। दधानशक्तिमभयां त्रिमुखं षड्भुजा प्रभुः सदाशिवोऽग्निरूपी मा आग्नेयां पातु सर्वदा। अष्टाध्वजभुजोपेतो दण्डाभयकरो विभुः यमरूपी महादेवो दक्षिणास्यां सदावतु। खड्गाभयकरो धीरो रक्षो गणनिषेवितः रक्षोरूपी महेशो मां नैऋत्यां सर्वदावतु। पाशाभयभुजः सर्व रत्नाकरनिषेवितः वरुणात्मा महादेव पश्चिमे मां सदावतु। गदाभयकरप्राण नायकः सर्वदा गतिः वायव्यां वारुरात्मा मां शङ्करः पातु सर्वदा। शङ्खाभयकरोऽस्तु मां नायकः परमेश्वरः सर्वात्मा नन्ददिग्भागे पातु मां शङ्करप्रभुः। शूलाभयकरः सर्व विद्यानामधिनायकः ईशानात्मा तथेशान्यां पातु मां परमेश्वरः। ऊर्ध्वभागे ब्रह्मरूपी विश्वात्माधः सदावतु। शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः। भूमध्यं सर्वलोकेश स्त्रीणेते लोचनेवतु। भ्रूयुग्मं गिरिशः पातु कर्णो पातु महेश्वरः। नासिकायां मे महादेव अष्टो पातु वृषध्वजः। जिह्वा मे दक्षिणामूर्ति दन्तान् मे गिरिशोऽवतु। मृत्युञ्जयमुखं पातु कण्ठं मे नागभूषणः। पिनाकी मत्करो पातु त्रिशूली हृदयं मम। पञ्चवक्त्रस्तनो पातु उदरं जगदीश्वरः। नाभिं पातु विरूपाक्ष पार्श्वो मे पार्वतीपतिः। कटिद्वयं गिरीशो मे पृष्ठं मे प्रमथाधिपः। गुह्यं महेश्वरः पातु मुमोरो पातु भैरवः। जानुने मे जगद्धरता जङ्घे मे जगदम्बिका। पादौ मे सततं पातु लोकवन्द्यं सदाशिवः। गिरिशः पातु मे भार्या भव पातु सुतान् मम। मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः। सर्वाङ्गं मे सदा पातु कालकाल सदा शिवः। एतत्ते कवचं पुण्यं देवता न च दुर्लभं। मृतसञ्जीवनं नाम्ना महादेवेन कीर्तितं। सहस्रावर्तनं चास्य पुरश्चरणमिति ऋतं। यः पठेत् शृणुया नित्यं श्रावयेत् सुसमाहितः। अकालमृत्युनिर्जत्य सदायुष्यं समश्रुते। हस्तेनैवा यदा स्पृष्टा मृतं सञ्जीवतात्यसो। अधयो व्याधयस्तस्य न भवन्ति कदाचन। कालमृत्युमपि प्राप्तो मसो जयति सर्वदा। अणिमादिगुणेश्वर्यं लभते मानवोत्तमः। युद्धारम्भे पठेद्वेद अष्टाविंशतिवारकं। युद्धमध्ये स्थितः शत्रु सद्य सर्वे न दृश्यते। न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै। विजयं लभते देव युद्धमध्येऽपि सर्वदा। प्रातरुत्थाय सततं यः पठेत् कवचं शुभम्। अक्षय्य लभते सौख्यमिह लोके परत्र च। सर्वव्याधिर्विनिर्मुक्त सर्वरोगविवर्जितः। अजरामरुणो भूत्वा सदा षोडशवार्षिकः। विरिञ्चखिलान् लोकान् प्राप्यं भोगांश्च दुर्लभान्। तस्मादिदं महागोप्यं कवचं समदाहृतम्। मृतसञ्जीवनं नाम्ना देवतेरपि दुर्लभम्। इति श्रीवसिष्ठकृतं मृतसञ्जीवनं स्तोत्रं सम्पूर्णम्। ॐ एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरं। मृतसञ्जीवनं नाम्ना कवचं प्रजपे सदा। सारात्सारतरं पुण्यं गुह्याद्गुह्यतरं शुभं। महादेवस्य कवचं मृतसञ्जीवनामकं। समाहितमना भूत्वा शृणुष्व कवचं शुभं। श्रुत्वेतद्दिव्यकवचं रहस्यं कुरु सर्वदा। वराभयकरो यजवा सर्वदेवनिषेवितः। मृत्युञ्जयो महादेव प्राचा मां पातु सर्वदा। दधानशक्तिमभयां त्रिमुखं षड्भुजा प्रभुः। सदाशिवोऽग्निरूपी मा आग्नेयां पातु सर्वदा। अष्टाध्वजभुजोपेतो दण्डाभयकरो विभुः। यमरूपी महादेवो दक्षिणास्यां सदावतु। खड्गाभयकरो धीरो रक्षो गणनिषेवितः। रक्षोरूपी महेशो मां नैऋत्यां सर्वदावतु। पाशाभयभुजः सर्व रत्नाकरनिषेवितः। वरुणात्मा महादेव पश्चिमे मां सदावतु। गदाभयकरप्राण नायकः सर्वदा गतिः। वायव्यां वारुरात्मा मां शङ्करः पातु सर्वदा। शङ्खाभयकरोऽस्तु मां नायकः परमेश्वरः। सर्वात्मा नन्ददिग्भागे पातु मां शङ्करप्रभुः। शूलाभयकरः सर्व विद्यानामधिनायकः। ईशानात्मा तथेशान्यां पातु मां परमेश्वरः। ऊर्ध्वभागे ब्रह्मरूपी विश्वात्माधः सदावतु। शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः। भूमध्यं सर्वलोकेश स्त्रीणेते लोचनेवतु। भ्रूयुग्मं गिरिशः पातु कर्णो पातु महेश्वरः। नासिकायां मे महादेव अष्टो पातु वृषध्वजः। जिह्वा मे दक्षिणामूर्ति दन्तान् मे गिरिशोऽवतु। मृत्युञ्जयमुखं पातु कण्ठं मे नागभूषणः पिनाकी मत्करो पातु त्रिशूली हृदयं मम। पञ्चवक्त्रस्तनो पातु उदरं जगदीश्वरः नाभिं पातु विरूपाक्ष पार्श्वो मे पार्वतीपतिः। कटिद्वयं गिरीशो मे पृष्ठं मे प्रमथाधिपः गुह्यं महेश्वरः पातु मुमोरो पातु भैरवः। जानुने मे जगद्धर्ता जङ्घे मे जगदम्बिका पादौ मे सततं पातु लोकवन्द्यं सदाशिवः। गिरिशः पातु मे भार्या भव पातु सुतान् मम। मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः सर्वाङ्गं मे सदा पातु कालकाल सदाशिवः। एतत्ते कवचं पुण्यं देवता न च दुर्लभं मृतसञ्जीवनं नाम्ना महादेवेन कीर्तितं। सहस्रावर्तनं चास्य पुरश्चरणमितीरितं यः पठेत् शृणुयात् नित्यं श्रावयेत्सु समाहितः। अकालमृत्युनिर्जत्य सदायुष्यं समश्रुते हस्तेनैव यदा स्पृष्टा मृतं सञ्जीवतात्यसो। अधयो व्याधयस्तस्य न भवन्ति कदाचन कालमृत्युमपि प्राप्तो जयति सर्वदा। अणिमादिगुणेश्वर्यं लभते मानवोत्तमः। युद्धारम्भे पठेद्वेद अष्टाविंशतिवारकं युद्धमध्ये स्थितः शत्रु सद्य सर्वे न दृश्यते। न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै। विजयं लभते देव युद्धमध्येऽपि सर्वदा। प्रातरुत्थाय सततं यः पठेत् कवचं शुभम् अक्षय्य लभते सौख्यमिह लोके परत्र च। सर्वव्याधिर्विनिर्मुक्त सर्वरोगविवर्जितः अजरामरुणो भूत्वा सदा षोडशवार्षिकः। विरिञ्चखिलान् लोकान् प्राप्यं भोगांश्च दुर्लभान् तस्मादिदं महागोप्यं कवचं समदाहृतम्। मृतसञ्जीवनं नाम्ना देवतेरपि दुर्लभम् इति श्रीवसिष्ठकृतं मृतसञ्जीवनं स्तोत्रं सम्पूर्णम्। ॐ एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरं मृतसञ्जीवनं नाम्ना कवचं प्रजपे सदा। सारात्सारतरं पुण्यं गुह्याद्गुह्यतरं शुभं महादेवस्य कवचं मृतसञ्जीवनामकं। समाहितमना भूत्वा शृणुष्व कवचं शुभं। श्रुत्वेतद्दिव्यकवचं रहस्यं कुरु सर्वदा। वराभयकरो यजवा सर्वदेवनिषेवितः मृत्युञ्जयो महादेव प्राचा मां पातु सर्वदा। दधानशक्तिमभयां त्रिमुखं षड्भुजा प्रभुः सदाशिवोऽग्निरूपी मा आग्नेयां पातु सर्वदा। अष्टाध्वजभुजोपेतो दण्डाभयकरो विभुः यमरूपी महादेवो दक्षिणास्यां सदावतु। खड्गाभयकरो धीरो रक्षो गणनिषेवितः। रक्षोरूपी महेशो मां नैऋत्यां सर्वदावतु। पाशाभयभुजः सर्व रत्नाकरनिषेवितः वरुणात्मा महादेव पश्चिमे मां सदावतु। गदाभयकरप्राण नायकः सर्वदा गतिः वायव्यां वारुरात्मा मां शङ्करः पातु सर्वदा। शङ्खाभयकरोऽस्तु मां नायकः परमेश्वरः सर्वात्मा नन्ददिग्भागे पातु मां शङ्करप्रभुः। शूलाभयकरः सर्व विद्यानामधिनायकः ईशानात्मा तथेशान्यां पातु मां परमेश्वरः। ऊर्ध्वभागे ब्रह्मरूपी विश्वात्माधः सदावतु शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः। भूमध्यं सर्वलोकेश स्त्रीणेते लोचनेवतु भ्रूयुग्मं गिरिशः पातु कर्णो पातु महेश्वरः। नासिकायां मे महादेव अष्टो पातु वृषध्वजः जिह्वा मे दक्षिणामूर्ति दन्तान् मे गिरिशोऽवतु। मृत्युञ्जयमुखं पातु कण्ठं मे नागभूषणः पिनाकी मत्करो पातु त्रिशूली हृदयं मम। पञ्चवक्त्रस्तनो पातु उदरं जगदीश्वरः नाभिं पातु विरूपाक्ष पार्श्वो मे पार्वतीपतिः। कटिद्वयं गिरीशो मे पृष्ठं मे प्रमथाधिपः गुह्यं महेश्वरः पातु मुमोरो पातु भैरवः। जानुने मे जगद्धर्ता जङ्घे मे जगदम्बिका पादौ मे सततं पातु लोकवन्द्यं सदाशिवः। गिरिशः पातु मे भार्या भव पातु सुतान् मम। मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः सर्वाङ्गं मे सदा पातु कालकाल सदा शिवः। एतत्ते कवचं पुण्यं देवता न च दुर्लभं मृतसञ्जीवनं नाम्ना महादेवेन कीर्तितं। सहस्रावर्तनं चास्य पुरश्चरणमितीरितं यः पठेत् शृणुया नित्यं श्रावयेत्सु समाहितः। अकालमृत्युनिर्जत्य सदायुष्यं समश्रुते हस्तेनैवा यदा स्पृष्टा मृतं सञ्जीवतात्यसो। अधयो व्याधयस्तस्य न भवन्ति कदाचन कालमृत्युमपि प्राप्तो मसो जयति सर्वदा। अणिमादिगुणेश्वर्यं लभते मानवोत्तमः। युद्धारम्भे पठेद्वेद अष्टाविंशतिवारकं युद्धमध्ये स्थितः शत्रु सद्य सर्वे न दृश्यते। न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै। विजयं लभते देव युद्धमध्येऽपि सर्वदा। प्रातरुत्थाय सततं यः पठेत् कवचं शुभम् अक्षय्य लभते सौख्य मिह लोके परत्र च। सर्वव्याधिर्विनिर्मुक्त सर्वरोगविवर्जितः अजरामरुणो भूत्वा सदा षोडशवार्षिकः। विरिञ्चखिलान् लोकान् प्राप्यं भोगांश्च दुर्लभान् तस्मादिदं महागोप्यं कवचं समदाहृतम्। मृतसञ्जीवनं नाम्ना देवतेरपि दुर्लभम् इति श्रीवसिष्ठकृतं मृतसञ्जीवनं स्तोत्रं सम्पूर्णम्। ॐ एवमाराध्य गौरीशं। देवं मृत्युञ्जयेश्वरम्। मृतसञ्जीवनं नाम्ना कवचं प्रजपेत् सदा। सारात् सारतरं पुण्यं गुह्याद् गुह्यतरं शुभं। महादेवस्य कवचं मृतसञ्जीवनामकम्। समाहितमना भूत्वा शृणुष्व कवचं शुभं। श्रुत्वेतद्दिव्यकवचं रहस्यं कुरु सर्वदा। वराभयकरो यजवा सर्वदेवनिषेवितः। मृत्युञ्जयो महादेव प्राचा मां पातु सर्वदा। दधानशक्तिमभयां त्रिमुखं षड्भुजा प्रभुः। सदाशिवोऽग्निरूपी मा आग्नेयां पातु सर्वदा। अष्टाध्वजभुजोपेतो दण्डाभयकरो विभुः। यमरूपी महादेवो दक्षिणास्यां सदावतु। खड्गाभयकरो धीरो रक्षो गणनिषेवितः। रक्षोरूपी महेशो मां नैऋत्यां सर्वदावतु। पाशाभयभुजः सर्व रत्नाकरनिषेवितः। वरुणात्मा महादेव पश्चिमे मां सदावतु। गदाभयकरप्राण नायकः सर्वदा गतिः। वायव्यां वारुरात्मा मां शङ्करः पातु सर्वदा। शङ्खाभयकरोऽस्तु मां नायकः परमेश्वरः। सर्वात्मा नन्ददिग्भागे पातु मां शङ्करप्रभुः। शूलाभयकरः सर्व विद्यानामधिनायकः। ईशानात्मा तथेशान्यां पातु मां परमेश्वरः। ऊर्ध्वभागे ब्रह्मरूपी विश्वात्माधः सदावतु। शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः। भूमध्यं सर्वलोकेश स्त्रीणेते लोचनेवतु। भ्रूयुग्मं गिरिशः पातु कर्णो पातु महेश्वरः। नासिकायां मे महादेव अष्टो पातु वृषध्वजः। जिह्वा मे दक्षिणामूर्ति दन्तान् मे गिरिशोऽवतु। मृत्युञ्जयमुखं पातु कण्ठं मे नागभूषणः। पिनाकी मत्करो पातु त्रिशूली हृदयं मम। पञ्चवक्त्रस्तनो पातु उदरं जगदीश्वरः। नाभिं पातु विरूपाक्ष पार्श्वो मे पार्वतीपतिः। कटिद्वयं गिरीशो मे पृष्ठं मे प्रमथाधिपः। गुह्यं महेश्वरः पातु मुमोरो पातु भैरवः। जानुने मे जगद्धर्ता जङ्घे मे जगदम्बिका। पादौ मे सततं पातु लोकवन्द्यं सदाशिवः। गिरिशः पातु मे भार्या भव पातु सुतान् मम। मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः। सर्वाङ्गं मे सदा पातु कालकाल सदा शिवः। एतत्ते कवचं पुण्यं देवता न च दुर्लभं। मृतसञ्जीवनं नाम्ना महादेवेन कीर्तितं। सहस्रावर्तनं चास्य पुरश्चरणमितीरितं। यः पठेत् शृणुया नित्यं श्रावयेत्सु समाहितः। अकालमृत्युनिर्जत्य सदायुष्यं समश्रुते। हस्तेनैवा यदा स्पृष्टा मृतं सञ्जीवतात्यसो। अधयो व्याधयस्तस्य न भवन्ति कदाचन। कालमृत्युमपि प्राप्तो मसो जयति सर्वदा। अणिमादिगुणेश्वर्यं लभते मानवोत्तमः। युद्धारम्भे पठेद्वेद 28वारकम्। युद्धमध्ये स्थितः शत्रु सद्य सर्वे न दृश्यते। न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै। विजयं लभते देव युद्धमध्येऽपि सर्वदा। प्रातरुत्थाय सततं यः पठेत् कवचं शुभम्। अक्षय्य लभते सौख्यमिह लोके परत्र च। सर्वव्याधिर्विनिर्मुक्त सर्वरोगविवर्जितः। अजरामरुणो भूत्वा सदा षोडशवार्षिकः। विरिञ्चखिलान् लोकान् प्राप्यं भोगांश्च दुर्लभान्। तस्मादिदं महागोप्यं कवचं समदाहृतम्। मृतसञ्जीवनं नाम्ना देवतेरपि दुर्लभम्। इति श्रीवसिष्ठकृतं मृतसञ्जीवनं स्तोत्रं सम्पूर्णम्।